किं प्रमालक्षणम् उक्तम्। इदानीं तार्किकास्तु इत्यारभ्य वक्तव्यम्। तार्किकास्तु प्रमाकरणं प्रमाणं यथार्थानुभवः प्रमा इति। प्रमाकरणं प्रमाणम् इत्यत्र भेदः नास्ति, किन्तु प्रमालक्षणे नाम यथार्थानुभवत्वं प्रमायः लक्षणम् इत्युच्यते। तत्र यथार्थत्वं च किं तद्वदि तत्प्रकारकत्वं तादृशप्रमात्वम् अत्र नाङ्गीकर्तुं शक्यते। कुतः इत्युक्ते अत्र किम् अनुवादस्य इत्युक्ते अनुभवात्मकस्य अनुवादस्य प्रमात्वं नेष्यते, तार्किकैः तु इष्यते। शाब्दबोधस्य इति एवं शाब्दबोधस्य तर्हि तार्किकैस्तु इष्यते इति कृत्वा यथार्थ अनुभवः प्रमा इत्युक्तम्। अत्र अनुभवत्वम् अस्ति चेदपि प्रमातुं नेष्यते इति कृत्वा तत्र अतिव्याप्तिः स्यात् तादृशलक्षणस्वीकारे, तस्मात् तन्न स्वीक्रियते इति। एतादृशं मते अनुविधेः अस्ति खलु? अस्ति अस्ति। यथार्थानुभवत्वं प्रमायाः लक्षणम् इति न स्वीकर्तुं शक्यते इति। अनुभव प्रमाकरणं प्रमाणं यथार्थानुभवः प्रमा अनुभवश्च स्मृतिव्यतिरिक्तं ज्ञानम् इति लक्षयति। तद् इत्युक्ते यथार्थानुभवः प्रमा इति यदुक्तं तद् अस्माभिः स्वीकर्तुं न शक्यते इति। तद् लक्षणं यथार्थानुभवत्वम् इति लक्षणं, यथार्थत्वे सति अनुभवत्वम् इति यद् लक्षणं तद् अतिव्याप्तम् इति उच्यते। तद् अनुवादस्य अप्रामाण्यसाधनात् अस्माभिः अनुवादस्य अप्रामाण्यं साधयन्ति, नाम अग्रे मेघण्टे तत्र साधयिष्यमाणत्वादेव अनुवादस्य अप्रामाण्यस्य साधयिष्यमाणत्वादेव तत्र अतिव्याप्तिः स्यात् इत्युच्यते। अनुवादस्य अप्रामाण्यसाधनात् तद्व्यावर्तकस्य च पदस्य अत्र अभावात् इत्युक्ते लक्षणवाक्ये अभावात् लक्षणस्य अतिव्याप्तिः इति। पदस्य अत्र अभावात् अतिव्याप्तं, तद् लक्षणम् अतिव्याप्तम्। इदानीं तस्मात् किं जातं, तार्किकमते यथा प्रमालक्षणमस्ति तत्तु न स्वीकर्तुं न शक्यते, स्वीकर्तुं शक्यते न शक्यते इति। अनुभूतिप्रमाणमिति प्राभाकरमतम्। एवम् अनुभवस्य सर्वस्यापि अनुभवस्य प्रमात्वम् इष्यते, स्मृतेः प्रमात्वं नेष्यते इति। अनुभूतिप्रमाणम् इत्युक्ते प्रमा, स्मृतिव्यतिरिक्ता च संवित् ज्ञानम् अनुभूतिः इति। स्मृतिव्यतिरिक्तं ज्ञानम् अनुभवः इति। स्मृतिव्यतिरिक्तस्य ज्ञानस्यैव अनुभवत्वम् इत्युक्ते ज्ञानसामान्यस्य अनुभवसामान्यस्य प्रमात्वम् इष्यते इत्याशयः। तथा सति पूर्वोक्तदोषस्तु भवति इत्युक्ते अनुवादे अतिव्याप्तिः स्यादिति, अनुवादस्य प्रमात्वं नेष्यते तत्र अतिव्याप्तिः स्यात् इति अस्ति, तदत्र नोच्यते, दूषणान्तरम् उच्यते। तदपि भ्रमादीनां साधनात् तेषामपि स्मृतिव्यतिरिक्तत्वात् तेषु अतिव्याप्तम्। अनुभवेषु अपि नाम तेषां मते भ्रमज्ञानमेव नास्ति इति कृत्वा तैः तथा लक्षणं कृतं, किन्तु तादृशलक्षणम् अस्माभिः कुतः न स्वीकर्तुं शक्यते इत्युक्ते भ्रमः अङ्गीकृतः इति। तर्हि तद् भ्रमस्य प्रथमं साधनं कर्तव्यं, तदनन्तरमेव किं लक्षणं दूषयितुं शक्यते। इदमपि तत्रैव साध्यते इति। एवं तदपि भ्रमादीनां साधनात् इत्युक्ते मेघण्डे साधनात् साधयिष्यमाणत्वात् इति। तेषामपि स्मृतिव्यतिरिक्तत्वात्, भ्रमस्यापि स्मृतिव्यतिरिक्तम् अस्ति इति कृत्वा स्मृतिव्यतिरिक्तत्वात् भ्रमे अतिव्याप्तिः स्यात् तस्य लक्षणस्य। किञ्च इदम् एकं दूषणं। द्वितीयं किञ्च सर्वज्ञानेष्वपि आत्मा ज्ञानस्वरूपं विषयश्च विषयः इति तृतीयमपि प्रकाशते। इदानीं पूर्वदूषणापेक्षया किञ्च इति दूषणान्तरं किमर्थं क्रियते इत्युक्ते पूर्वदूषणं तैः एवं वारयितुं शक्यते, नाम सामान्यतया भ्रमः अस्माभिः नाङ्गीक्रियते इति कृत्वा ततः लक्षणं कृतम् इति सामान्यरीत्या तस्य खण्डनं कर्तुं शक्यते खलु। तर्हि तत्र एवं वक्तुं शक्यते, तर्हि तथा अस्तु, तथापि नाम भवन्मतरीत्यापि एवं लक्षणं कर्तुं न शक्यते इति दूषणाय किञ्च इति उच्यते। किञ्च सर्वज्ञानेष्वपि आत्मा ज्ञानस्वरूपं विषयः इति तृतीयमपि प्रकाशते। सर्वेष्वपि ज्ञानेषु इत्युक्ते एवं त्रिपुटी भासते इति। सर्वेष्वपि ज्ञानेषु इत्युक्ते अनुभवस्मृतिसाधारण्येन सर्वेष्वपि ज्ञानेषु आत्मा
इत्युक्ते ज्ञानाश्रयः एवं ज्ञानस्वरूपं विषयः ज्ञानम् एवं विषयः अपि प्रकाशते। अत्र कः विशेषः इत्युक्ते सर्वेष्वपि ज्ञानेषु आत्मा ज्ञानम् उभयमपि प्रत्यक्षम् एवं प्रमा इति नाम ज्ञानांशे प्रामाण्यमपि अस्ति इति ज्ञानांशे एवम् आत्मांशे च प्रामाण्यमपि अस्ति इति तैः किम् अङ्गीक्रियते। तत्तु न शक्यते इत्युच्यते। सर्वत्र च आत्मस्वात्मांशयोः आत्मा इत्युक्ते ज्ञानाश्रयः इति स्वात्मा इत्युक्ते ज्ञानस्वरूपम् आत्मांशे स्वात्मांशे ज्ञानांशे च अंशयोः प्रमाणत्वं प्रत्यक्षत्वम् अपि अस्ति इति तेषां मतम्। विषयांशे नाम प्रत्यक्षज्ञाने अपरोक्षत्वम् अनुमित्यादिषु परोक्षत्वम् स्मृतौ अपि परोक्षत्वम् किन्तु आत्मांशे एवं ज्ञानांशे च सर्वत्र परोक्षज्ञानं वा अस्तु अपरोक्षज्ञानं वा अस्तु स्मृतिर्वा भवतु सर्वत्र आत्मांशे ज्ञानांशे च प्रत्यक्षत्वम् एवं प्रमात्वं च अस्ति इति तेषां मतम्। स्मृतिर्वा भवतु प्रामाण्यमस्ति इति। एवं ततश्च तर्हि कः दोषः इदानीं स्मृतौ आत्मांशे ज्ञानांशे च प्रमात्वं वक्तव्यम् उक्तलक्षणस्य तत्र अव्याप्तिः स्यात् इति। स्मृतौ अनुभवत्वं नास्ति अनुभूतिप्रमाणम् इत्येव उक्तं तर्हि अनुभवत्वमेव प्रमाणस्य लक्षणम् स्मृतौ अनुभवत्वं नास्ति इति कृत्वा स्मृतौ अव्याप्तिः स्यात् इति। सर्वत्र च आत्मस्वात्मांशयोः प्रमाणत्वं प्रत्यक्षत्वम् अपि अस्ति इति तेषां मतं प्राभाकराणां मतं। ततश्च स्मृतिव्यतिरिक्तज्ञानस्यैव प्रमाणत्वे तदुक्तं खलु स्मृतिव्यतिरिक्तस्य ज्ञानस्यैव अनुभूतेरेव प्रमात्वम् इत्युक्तं तर्हि स्मृतिव्यतिरिक्तज्ञानस्यैव प्रमाणत्वे स्मृतेरात्मस्वात्मांशयोरप्रामाण्यं स्यात् इति अव्याप्तिरस्ति इति नाम भवन्मतेऽपि दोषः वर्तते इति कृत्वा तल्लक्षणमपि इत्युक्ते अनुभवत्वं प्रमात्वम् इति लक्षणमपि अस्माभिः स्वीकर्तुं न शक्यते तत्र दोषः वर्तते इति। इदानीं बौद्धमतरीत्या यल्लक्षणमस्ति तदपि स्वीकर्तुं न शक्यते इत्युच्यते। अविसंवादिविज्ञानं प्रमाणं प्रमाणं नाम प्रमा इति अविसंवादित्वं नाम किम् अविसंवादी यत् ज्ञानं भवति तदेव प्रमा इति उक्तम्। अविसंवादित्वं नाम किं ज्ञानस्य इत्युक्ते अविसंवादित्वम् अर्थक्रियाकारित्वं सबलप्रवृत्तिजनकत्वम् इति वा अथवा कारणत्वम् इति वा वक्तुं शक्यते। अविसंवादित्वं च अर्थक्रियाकारित्वम् इति बौद्धाः। तर्हि यत् ज्ञानं सफलप्रवृत्तिजनकं भवति तत् ज्ञानमेव प्रमा भवति इति शब्दस्य प्रयोजनम् इत्येवर्थः। अविसंवादिविज्ञानं प्रमाणम् अविसंवादित्वं च अर्थक्रियाकारित्वम् इति बौद्धाः। तत्र कः दोषः इत्युक्ते तत्र अव्याप्तिरपि स्यात् अधिव्याप्तिरपि स्यात् इत्युच्यते। तत्र भूतभविष्यद्विषयस्य अनुमानस्य अविसंवादि किम् अर्थक्रियाकारित्वाभावात् अप्रामाण्यं स्यात् इति अव्याप्तिः। इत्युक्ते अनुमितेः प्रामाण्यमिष्यते किन्तु यत्र साध्यं वा साध्यमेव भवितुमर्हति साध्यं वा हेतुर्वा भूतभविष्यद्विषयकं विषयः भवति इत्युक्ते भूतभविष्यद् भवति भूतं वा भविष्यद् वा भवति अनुमानम् इत्युक्ते अनुमितिः इत्येव आशयः। एवमेव तत्र अनुमितेः किं भूतभविष्यद्विषयकत्वादेव तत्र अर्थक्रिया न भवितुमर्हति इत्युक्ते सफलक्रिया तस्मात् न भवितुमर्हति तद्विषयक न तदानीं न भवति। अनन्तरं कुत्रचित् जायते चेत् तत् स्मरणादेव भवति अनुमित्या न भवति। साक्षात् अनुमित्युत्तरम् अर्थक्रिया भवति चेदेव अनुमितेः अर्थक्रियाकारित्वं भवति। तत्र नाम यद् अनुमितं तद् पुनः स्मर्यते तदनन्तरम् अर्थक्रिया जायते चेत् तत्र स्मरणादेव अर्थक्रिया न तु अनुमित्या। तर्हि तत्र अव्याप्तिः स्यादिति। तत्र भूतभविष्यद्विषयस्य अनुमानस्य इत्युक्ते अनुमितेः अर्थक्रियाकारित्वाभावात् अप्रामाण्यं स्यात्। अप्रामाण्यं स्यात् इत्युक्ते प्रमात्वं न स्यात् इति। एवं स्मृतेश्च क्वचित् अर्थक्रियाकारित्वात् इदानीम् अत्रैव भूतभविष्यद्विषयक अनुमितिः यत्र जाता तदनन्तरं
तत् स्मरणात् अर्थक्रिया दृश्यते, सफलप्रवृत्तिः दृश्यते इति कृत्वा कुत्रचित् तर्हि तादृशस्मरणस्य अर्थक्रियाकारित्वम् अस्ति इति कृत्वा स्मृतेरपि प्रामाण्यं स्यात् इति अतिव्याप्तिः। स्मृतेश्च क्वचित् अर्थक्रियाकारित्वात् प्रामाण्यं स्यात् इति किं जातं तदपि स्वीकर्तुं नाम अविसंवादिविज्ञानं प्रमा इत्यपि स्वीकर्तुं न शक्यते इति। तस्मात् किं जातं यत् लक्षणम् अस्माभिः उक्तम् इत्युक्ते किम् अज्ञाततत्त्वार्थज्ञानं प्रमा इति यदुक्तं तदेव स्वीकर्तव्यम् इति। अज्ञाततत्त्वार्थज्ञानत्वं प्रमायाः लक्षणम् इति। तस्मात् अज्ञाततत्त्वार्थज्ञानसाधनमेव नः प्रमाणमिति निर्णीतं तद्विशेषान् अथ ब्रूवेत्। तस्मात् किं प्रमा नाम अज्ञाततत्त्वार्थज्ञानम् एव भवति, तत् साधनमेव इत्युक्ते तत्करणमेव प्रमाणम् इति निर्णीतम्। नः अस्माकं प्रमाणं निर्णीतमिति। तस्मात् अज्ञाततत्त्वार्थज्ञानसाधनमेव नः अस्माकं प्रमाणमिति निर्णीतम्। इदानीं तेषां प्रमाणानां विशेषान् अथ एतदनन्तरं ब्रूवे। तदेव प्रत्यक्षम् अनुमानं च शाब्दं चोपमितिस्तथा अर्थापत्तिरभावस्य षट्प्रमाणानि मादृशाम्। अत्र प्रमाणशब्दस्य प्रमाणपरत्वं वा प्रमापरत्वं वा वक्तुं शक्यते, उभयतापि योजयितुं शक्यते इत्येव वक्तव्यम्। कुतः इत्युक्ते कस्यचित् प्रमात्वम् अस्ति, कस्यचित् प्रमाणत्वम् अस्ति, तर्हि उभयता योजनमेव इष्यते, नाम ग्रन्थकर्तॄणां तथैव विवक्षा वर्तते इत्येव वक्तव्यम्। अन्यथा प्रत्यक्षस्थले दोषो नास्ति। प्रत्यक्षम् इति प्रमाणपरतया वक्तुं शक्यते, अनुमानम् इत्यपि प्रमाणपरतया वक्तुं शक्यते, प्रमाणम् इति वक्तुं शक्यते। शाब्दं तु न प्रमाणं किन्तु प्रमा एव। तर्हि तत्र प्रमात्वमेव वर्तते न तु प्रमाणत्वम् इति कृत्वा तथा योजनं न सम्भवति। तस्मात् उभयतापि योजनं शक्यते इत्युच्यते चेत् अत्र शाब्दमित्यनेन प्रमापरतया वक्तव्यम्, अथवा लक्षणां स्वीकृत्य तत्करणपरतया प्रमाणत्वमस्ति इति वक्तव्यम्। प्रत्यक्षम् अनुमानं च शाब्दं च उपमितिस्तथा। उपमितिः इदमपि अत्रापि किं प्रमात्वम् एव वर्तते, प्रमाणत्वं नास्ति। तर्हि उपमितिः इत्यनेन उपमानं विवक्षितम् इति वक्तव्यं। प्रमाणपरतया उच्यते चेत्, प्रमापरतया उच्यते चेत् उपमितिरेव विवक्षिता, अनुमानस्थले अनुमितिः विवक्षिता इति वक्तव्यं तावदेव। तथा अर्थापत्तिरभावश्च, अर्थापत्तिस्थलेपि दोषो नास्ति, अभावस्थलेपि दोषो नास्ति। उभय नाम प्रमाणपरतयापि शब्दस्य प्रयोगः वर्तते, प्रमापरतया अपि अस्ति इति कृत्वा दोषो नास्ति। अभावः इत्यनेन अत्र अनुपलब्धिः विवक्षिता। अभावविषयकत्वाद् वा स्वस्य अभावरूपत्वाद् वा वक्तुं शक्यते। अर्थापत्तिरभावश्च षट्प्रमाणानि मादृशाम्। इदानीं सामान्यरीत्या नाम केषाञ्चित् मते एकमेव प्रमाणं, केषाञ्चित् मते द्वयं वर्तते, एवं रीत्या सामान्यतया निरूपणं क्रियते। इत्युक्ते कौण्टिङ्ग् वत्। चार्वाकस्तावदेकं, चार्वाकस्य मते एकमेव प्रमाणम् अथवा प्रमा वा प्रत्यक्षम् एव प्रमाणम्। द्वितीयमपि एकवारं पठामि। चार्वाकस्तावदेकं द्वितीयमपि पुनर्बौद्धवैशेषिकौ द्वौ भासर्वज्ञश्च साङ्ख्यस्तृतयमुदयनाद्याश्चतुष्कं वदन्ति प्राहुप्राभाकराः पञ्चकमपि च वयं तेऽपि वेदान्तविज्ञाः षट्कं पौराणिकास्तु अष्टकम् अभिदधिरे सम्भवैतिह्ययोगात्। चार्वाकाः तावद् एकं प्रत्यक्षमेव प्रमाणम् इति वदन्ति। एवं द्वितीयमपि अपि पुनर्बौद्धवैशेषिकौ द्वौ बौद्धमते एवं वैशेषिकमते च द्वितीयम् इत्युक्ते प्रत्यक्षम् अनुमानम् इति द्वितीयं प्रमाणम् इति वदन्ति। भासर्वज्ञः इत्युक्ते न्यायैकदेशिन्, न्यायभूषणकारः। एवं न्यायभूषणकारः। भासर्वज्ञस्य साङ्ख्यमतेऽपि तृतीयं प्रत्यक्षम् अनुमानं शब्दः इति तृतीयम् तेषां प्रमाणत्वमस्ति इति। अनन्तरम् उदयनाद्याश्चतुष्कम्,
उदयनाचार्यस्य अनन्तरम् उदयनाचार्यः एवं तेषाम् अनन्तरं ये आगतवन्तः तेषां mateपि चतुष्कम् इत्युक्ते प्रत्यक्षम् अनुमानं उपमानं शब्दः इति चतुष्कं प्रमाणचतुष्कम् अस्ति इति वदन्ति प्राहुप्राभाकरा पञ्चकं प्राभाकरमते अर्थापत्तिरपि वर्तते अभावः नास्ति अभावस्य पदार्थस्यैव अभावात् अभावः इति अथवा अनुपलब्धिः एवम् इति प्रमाणं नास्ति अन्यत् सर्वमस्ति इति पञ्चकमपि च वयं तेऽपि वेदान्तविज्ञाः तेऽपि ते वेदान्तविज्ञाः वेदान्तिनः एवं वयं च षट्कम् उक्तरीत्या प्रत्यक्षम् अनुमानं शब्दः उपमितिः अर्थापत्तिः अभावः अनुपलब्धिः इति षट्कं प्रमाणम् इति वदन्ति पौराणिकास्तु अष्टकमपि दधिरे पौराणिकाः अष्टकं सम्भव ऐतिह्ययोगात् सम्भवः ऐतिह्यम् इति प्रमाणद्वयमपि स्वीकृत्य किं षट् नाम अष्टकं वर्तते इति तेषां मतं सम्भवः नाम इदानीं 150 एवम् अनुमाने अन्तर्भवति इति वक्तुं शक्यते एवम् ऐतिह्य एवं तत्रैव अस्ति ऐतिह्यः इत्युक्ते तत्रापि ऐतिह्यम् इत्युक्ते तस्य अज्ञातवक्तृकशब्दः इत्युक्ते एवं शब्दे एव शब्दप्रमाणे एव तस्य अन्तर्भावः कर्तुं शक्यते इति कृत्वा तदपि अस्माभिः न स्वीक्रियते इति इदं सर्वम् अग्रे प्रमेयखण्डे निरूप्यते तत्र इन्द्रियसन्निकर्षजं प्रमाणं प्रत्यक्षम् तत्र प्रत्यक्षप्रमाणस्य लक्षणं क्रमेण प्रत्यक्षम् अनुमानम् एवं रीत्या गच्छति तर्हि प्रथमं प्रत्यक्षप्रमाणस्य लक्षणम् इत्युक्ते प्रत्यक्षप्रमायाः लक्षणम् इन्द्रियसन्निकर्षजं प्रमाणम् इन्द्रियसन्निकर्षजन्यं ज्ञानं प्रमा प्रत्यक्षप्रमा इत्याशयः कानि पुनरिन्द्रियाणि उच्यते यथा नैयायिकैरुच्यते तद्वदेव चक्षुरसन घ्राणस्पर्शन श्रोत्राणि मनश्चेति षडिन्द्रियाणि चक्षुरिन्द्रियं रसनेन्द्रियं घ्राणेन्द्रियं स्पर्शनेन्द्रियम् इत्युक्ते त्वगिन्द्रियं श्रोत्रेन्द्रियं मनः इति षडिन्द्रियाणि तेषां स्थानविषये एवं तेषां भौतिकत्वविषये च उच्यते चक्षुर्नाम कनीनिकान्तर्गतं तेजः प्रथमं श्लोकस्य पाठं करोमि चक्षुर्नाम कनीनिकान्तर्गतं तेजोध जिह्वाग्रगस्तोयांशो रसनं क्षितेरवयवो घ्राणं च घोणोदरे सर्वाङ्गप्रसृताश्च मारुतलवास्त्वङ्नाम कर्णोदरव्योमैव श्रवणं मनस्तु विभु तद्देहे च कार्यावहम् चक्षुर्नाम कनीनिकान्तर्गतं तेजः चक्षुरिन्द्रियं कनीनिका इत्युक्ते किं कृष्णतारा तत्र विद्यमानं तेजो रूपं भवति तेजोरूपम् इन्द्रियं भवति चक्षुः एवं जिह्वाग्रगस्तोयांशो रसनं जिह्वाग्रवर्ती तोयांशः वंशः अभूतात्मकः आत्मकम् इन्द्रियं भवति रसनं क्षितेरवयवः घ्राणं क्षितेरवयवः इत्युक्ते पृथिव्यवयवः घ्राणं तत् कुत्र वर्तते घोणोदरे नासाग्रवर्ती घोणः नाम नासिका नासाग्रवर्ती भवति घ्राणेन्द्रियं सर्वाङ्गप्रसृताश्च मारुतलवास्त्वङ्नाम त्वगिन्द्रियं नाम सर्वाङ्ग इत्युक्ते सर्वशरीरवर्ती मारुतलवः मारुत नाम वायुः लवः नाम अंशः वायोरंशः वायोरवयवाः एव किं त्वगिन्द्रियं नाम इति तथा किमर्थम् इदानीम् अवयवपरतया सर्वत्र उच्यते तत्र तात्पर्यं नास्ति मारुतलवास्त्वङ्नाम कर्णोदरव्योमैव श्रवणं कर्णोदरे श्रवणेन्द्रियं कुत्र वर्तते इत्युक्ते कर्ण उदरे इत्युक्ते तस्य अन्तः वर्तते इति आशयः अग्रेण अन्तः वर्तते इति कर्णोदरव्योमैव तत्र विद्यमानं व्योम आकाशमेव श्रवणेन्द्रियं मनस्तु विभु
अत्र विशेषः नाम तार्किकमते मनसः अणुत्वं वर्तते अत्र तु किं विभुत्वं एवं तर्हि विभुत्वे सति कथं प्रत्येकं मनः कथं नाम कार्यजनकं कथं भवति इत्युक्ते तस्य देहे नाम देहावच्छिन्नस्यैव मनसः करणत्वम् ज्ञानजनकत्वं उच्यते ज्ञानजनकत्वं ज्ञानजनकत्वं मनस्तु विभुः तद् देहे च कार्यावहं देहे कार्यावहम् इत्युक्ते देहावच्छिन्नत्वेनैव कार्यजनकं भवति इत्याशयः एवं इदानीं तत्र नाम प्रत्येकस्य इन्द्रियस्य कथं तत्तद् नाम भूतसम्बन्धित्वं कथं भवति इति उच्यते प्रथमं चक्षुरिन्द्रियस्य तत्र रूपज्ञानस्य केनचित् कारणेन भवितव्यम् इति सामान्येन सिद्धौ कारणेन इति वा करणेन इति वा वक्तुं शक्यते रूपज्ञानस्य केनचित् करणेन भवितव्यं रूपज्ञानं प्रति किमपि करणम् अवश्यम् अपेक्षते एवं इति कृत्वा तस्य नाम करणत्वं कस्य भवति इत्युक्ते दीपादितेजसः एव रूपज्ञानहेतुत्वदर्शनात् दीपवत् आलोकते एवम् आलोकसंयोगः वर्तते चेदेव रूपज्ञानं भवति इति कृत्वा आलोकस्य तत्र सम्बन्धः वर्तते इति दृष्टम् इत्युक्ते तेजसः तर्हि तद्ग्राहकस्य इन्द्रियस्यापि तेजोरूपत्वम् इति उच्यते रूपज्ञानस्य केनचित् कारणेन भवितव्यमिति सामान्येन सिद्धौ दीपादितेजसः एव रूपज्ञानहेतुत्वदर्शनात् तैजसं चक्षुः कल्प्यते चक्षुषः तैजस्त्वं कल्प्यते इति वा तथा रसज्ञानस्यापि कारणकल्पनायां रसव्यञ्जकत्वम् अपामेव शुष्कवस्तुषु दृष्टम् इति इत्युक्ते शुष्कवस्तु इदानीं मुक्तावल्यामस्ति किं सक्तुरसाभिव्यञ्जकत्वं रस जलस्य दृष्टमिति कृत्वा इति तर्हि तद्वदेव अत्रापि शुष्कवस्तुषु रसाभिव्यञ्जकत्वम् अपामेव दृष्टम् इति कृत्वा रसनेन्द्रियस्यापि अप्स्त्वं कल्प्यते इति तथा रसज्ञानस्यापि कारणकल्पनायां रसव्यञ्जकत्वम् अपामेव शुष्कवस्तुषु दृष्टम् इति रसनम् आप्यतया कल्प्यते रसनेन्द्रियस्य आप्यत्वम् अथवा अप्स्त्वं जलीयत्वं कल्प्यते एवं चन्दनगतस्य पार्थिव निम्बत्वगनुलेपनस्य व्यञ्जकत्वदर्शनात् गन्धाभिव्यञ्जकत्वेन कल्प्यमानं घ्राणं पार्थिवं भवति इत्युक्ते चन्दन खण्डस्य नाम जले स्थापनं क्रियते चेत् तस्य गन्धः अनभिव्यक्तो भवति तदनन्तरं अनभिव्यक्तो भवति इत्युक्ते अभिव्यक्तिर्न भवति इति तस्य नाम गृहीतुं न शक्यते इति आशयः बहुकालं चन्दनखण्डस्य जले स्थापनं क्रियते चेत् तस्य गन्धः अस्माभिः ज्ञातुं न शक्यते गृहीतुं न शक्यते तर्हि तद्ग्रहणार्थं किं क्रियते निम्बत्वचः अनुलेपनं इत्युक्ते पेषणादिकं कृत्वा तद् निम्बवृक्ष नाम नीम् ट्री तस्य अनुलेपनं कृत्वा तस्य त्वचः एवं पेषणादिकं कृत्वा तथा कृत्वा किं चन्दनखण्डे स्थाप्यते चेत् तस्य गन्धः अभिव्यज्यते तर्हि कस्य गन्धाभिव्यञ्जकत्वं दृष्टम् इत्युक्ते पार्थिवस्य अंशस्य निम्बत्वक् इत्युक्ते पार्थिवपदार्थः इति कृत्वा पार्थिवस्य नाम एवं पार्थिवस्यैव निम्बत्वचः गन्धाभिव्यञ्जकत्वं दृष्टमिति कृत्वा घ्राणेन्द्रियस्यापि पार्थिवत्वं कल्प्यते एवं चन्दनगतस्य पार्थिव निम्बत्वगनुलेपनस्य गन्धाभिव्यञ्जकत्वदर्शनात् गन्धाभिव्यञ्जकत्वेन कल्प्यमानं घ्राणं पार्थिवं भवति एवं वायवीयत्वं त्वगिन्द्रियस्य वायवीयत्वं व्यजनपवनस्य च अङ्गसङ्गिसलिलस्पर्शाभिव्यञ्जकत्वदर्शनात् स्पर्शोपलम्भकस्य त्वगिन्द्रियस्य वायवीयत्वम् व्यजनपवनेन
अङ्गसङ्गिसलिल इत्युक्ते सर्वांशे शरीरे सर्वांशे सलिलसम्बन्धः वर्तते चेत् तस्य नाम यदा व्यजनपवनस्य सम्बन्धः नास्ति तदानीं शैत्यं नानुभूयते, किन्तु सम्बन्धानन्तरं शैत्यम् अनुभूयते इति कृत्वा पवनस्य अथवा वायोः किं स्पर्शाभिव्यञ्जकत्वमस्ति इति दृश्यते। तर्हि त्वगिन्द्रियस्यापि किं वायवीयत्वमस्ति इति कल्प्यते। व्यजनपवनस्य च अङ्गसङ्गिसलिलस्पर्शाभिव्यञ्जकत्वदर्शनात् स्पर्शोपलम्भकस्य त्वगिन्द्रियस्य वायवीयत्वम्। इदानीं किम् अवशिष्टं? श्रोत्रेन्द्रियम् अवशिष्टं। तस्य आकाशात्मकत्वम् उच्यते। एतादृशरीत्या नास्ति, अन्यया रीत्या परिशेषादिति वक्तव्यम्। शब्दग्राहकतया कल्प्यस्य श्रोत्रस्य तु परिशेषात् आकाशात्मकत्वम्। कथं परिशेषात् आकाशात्मकत्वम् इत्युक्ते तेजात्मकत्वं वा अथवा पार्थिवत्वं वा वायवीयत्वं वा अस्तु, किमर्थम् आकाशात्मकत्वम् उच्यते इत्युक्ते प्रत्येकस्यापि इन्द्रियस्य आरम्भकं यद् भूतं तद् अन्येन्द्रिय अनारम्भकमिति दृष्टम् इति। चक्षुरादीनां खलु अन्येन्द्रियारम्भकेण आरब्धत्वं न दृष्टम् इत्युक्ते अनारब्धत्वं दृष्टम् इति आशयः। आरब्धत्वं न दृष्टम् इति। चक्षुरादीनां खलु अन्येन्द्रियारम्भकं यत् द्रव्यम् अथवा भूतं तेन आरब्धत्वं न दृष्टम्, अनारब्धत्वं दृष्टमिति वा इति कृत्वा तेजः प्रभृतीनाम् अन्येन्द्रियारम्भकत्वात्। इदानीं चक्षुरिन्द्रियस्य अन्येन्द्रिय आरम्भकत्वात् इत्येव दृष्टं वा? तेजप्रभृतीनाम् अन्येन्द्रियारम्भकत्वात् तेषां श्रोत्रत्वं न सम्भवति। सत्यम्, अत्र योजनीयं। तेजप्रभृतीनाम् इत्युक्ते आकाशात् अन्यत् तेजः वास्तु अब्वास्तु पृथिवी वास्तु वायुः वास्तु तस्य सर्वस्य अन्येन्द्रियारम्भकत्वम् अस्ति इति कृत्वा कस्य नाम किम् अवशिष्यते? आकाशे एव अवशिष्यते इति कृत्वा आकाशात्मकत्वं श्रोत्रस्य कल्प्यते इति। तेजःप्रभृतीनाम् अन्येन्द्रिय आरम्भकत्वम् अस्ति। एवम् इति कृत्वा तेजोरूपत्वं आकाशस्य नास्ति। इदानीं किं वक्तव्यम्? अन्येन्द्रिय आरम्भकस्य किं श्रोत्रत्वं नाम श्रोत्रात्मकत्वं वक्तुं न शक्यते। तथैव दृष्टं सर्वत्र। चक्षुरेन्द्रियारम्भकं यद्द्रव्यं नाम तेजोरूपं द्रव्यं तद् अन्येन्द्रिय आरम्भकं नास्ति, चक्षुरेन्द्रियारम्भकमेव। तर्हि एवमेव श्रोत्रस्यापि किं वक्तव्यम्? अन्येन्द्रियारम्भकस्य द्रव्यस्य श्रोत्रात्मकत्वं वक्तुं न शक्यते। तर्हि इदानीं तेजः वास्तु अप्वास्तु पृथिवी वास्तु वायुर्वास्तु एतत् चतुष्कमपि अन्येन्द्रिय आरम्भकम्। तर्हि किम् अवशिष्यते? आकाश एव अवशिष्यते। तर्हि आकाशात्मकत्वं श्रोत्रस्य इति। तेजः प्रभृतीनाम् अन्येन्द्रिय आरम्भकत्वात् तेषां श्रोत्रत्वं न सम्भवति। भूतात्मत्वमेव च बहिरिन्द्रियाणां दृष्टं। भूतात्मकत्वमेव तर्हि एवं वक्तुं शक्यते श्रोत्रस्य तथा भूतात्मकत्वं मास्तु इत्यपि वक्तुं शक्यते खलु। किमर्थम् आकाशात्मकत्वं स्वीक्रियते इत्युक्ते सर्वस्यापि बहिरिन्द्रियस्य भूतात्मकत्वं दृष्टम्, अन्यस्य सर्वस्य दृष्टम् इति कृत्वा श्रोत्रस्यापि तथा उच्यते इति। भूतात्मकत्वमेव च बहिरिन्द्रियाणां दृष्टम् इति अवशिष्टस्य आकाशाख्यस्य भूतस्यैव श्रोत्रत्वम् इति। तर्हि तज्जातम्। इदानीम् श्रोत्रस्य आकाशात्मकत्वकल्पनाय एव एतादृश नाम कथनमपेक्षते वा? अनुमानेन साधयितुं शक्यते। शब्दस्य आश्रयः इति यथा नैयायिकैः अनुमानमुच्यते तद्वदेव नाम शब्दाश्रयत्वेन यद्द्रव्यं वर्तते तत् इदानीं शब्दस्य प्रत्यक्षार्थं श्रोत्रेन्द्रियं स्वीक्रियते।
शब्दस्य प्रत्यक्षार्थं कः सम्बन्धः? समवायसम्बन्धः। शब्दस्य समवायसम्बन्धः केन सह वर्तते? आकाशे आकाशेन सह एव वर्तते इति कृत्वा श्रोत्रस्य आकाशात्मकत्वम् इति स्वीक्रियते तैः। तद्वदेव अत्रापि वक्तुं शक्यते खलु। एतादृशकथनं किमर्थम् इत्युक्ते तथा अत्र वक्तुं न शक्यते। कुतः? शब्दस्य गुणत्वमेव नास्ति इत्येकम्। शब्देन सह समवायः इत्यपि वक्तुं न शक्यते। एवं समवायानङ्गीकारात् शब्दस्य द्रव्यत्वात् इत्यादि। तर्हि तथा अनुमानप्रयोगेन अत्र साधयितुं न शक्यते इति कृत्वा एवम् उक्तम् इति। तार्किकास्तु शब्दस्य आकाशगुणत्वात् तद्ग्राहकस्य श्रोत्रस्य आकाशात्मकत्वम् इति साधयन्ति। तद् तस्य गुणत्वा असिद्धेरयुक्तम्। तस्य गुणत्वमेव असिद्धम् इति। तद् अयुक्तम् इति योजनीयम्। तद् अयुक्तम् एवं बहुत्र वर्तते अत्र अस्मिन् ग्रन्थे। तत् इति कुत्र योजनीयम्? अयुक्तम् इत्यत्र योजनीयं। तद् अयुक्तम्। तस्य गुणत्वासिद्धेः तद् अयुक्तम्। तस्य शब्दस्य गुणत्वासिद्धेः गुणत्वम् असिद्धमिति कृत्वा तदयुक्तम्। किमयुक्तं? श्रोत्रस्य आकाशात्मकत्वं तेन रूपेण नाम शब्दस्य आकाशगुणत्वात् श्रोत्रस्य आकाशात्मकत्वम् इति यदुक्तं तदयुक्तम् अनुमानेन साधनादिकम् अयुक्तम् इति। मनस्तु तज्जातम्। इदानीं मनसः भूतात्मकत्वं वक्तव्यं वा इत्युक्ते न वक्तव्यं। कुतः? मनसः अन्तरिन्द्रियत्वात् बहिरिन्द्रियत्वं नास्ति। बहिरिन्द्रियत्वं मनसः नास्ति इति कृत्वा तस्य भूतात्मकत्वं न वक्तव्यम्। इदानीं मनसः सुखाद्यपरोक्षज्ञानसाधनेन्द्रियत्वेन कल्प्यते। मनः किमर्थं कल्प्यते? सुखाद्यपरोक्षज्ञानसाधनेन्द्रियत्वेन कल्प्यते। इदं नैयायिकैर्यथा उच्यते तद्वदेव लक्षणमपि तथैव कृतं। सुखाद्यपरोक्षज्ञानजनकत्वम् इति जनकत्वे सति इन्द्रियत्वं। सुखाद्यपरोक्षज्ञानसाधनेन्द्रियत्वेन कल्प्यते। तस्य च इदानीम् अत्र कः विशेषः? विभुत्वमस्ति। तस्य च विभुत्वं साधयिष्यते, मेयखण्डे साधयिष्यते। तथापि शरीरावच्छिन्नस्यैव तस्य इन्द्रियत्वम् इति तत्प्रदेशे एव कार्याणि करोति। तथापि शरीरावच्छिन्नस्यैव तस्य मनसः इन्द्रियत्वं वर्तते इति कृत्वा तत्प्रदेशे एव इत्युक्ते शरीरदेशे एव कार्याणि करोति। तद् मनः कार्याणि करोति। तद्देशे एव कार्याणि करोति इत्युक्ते ज्ञानं जनयति। रूपादिज्ञानेष्वपि इदानीं सुखादिज्ञानं प्रति मनसः करणत्वमस्ति इत्युक्तम्। अन्यत्र कुत्र कारणत्वं वर्तते इत्युच्यते। रूपादिज्ञानेष्वपि तत् मनः चक्षुरादिपरतन्त्रं प्रवर्तते एव। चक्षुरादिपरतन्त्रतया स्वातन्त्र्येण रूपादिग्रहणार्थं मनसः प्रवृत्तिर्नास्ति। चक्षुरादि पारतन्त्र्येण मनसः प्रवृत्तिः इत्युक्ते चक्षुरादिकं यदि तत्र संयुक्तं भवति तदानीं प्रवर्तते इत्युक्ते कारणं भवति, ज्ञानजनकं भवति। रूपादिज्ञानेष्वपि तत् मनः चक्षुरादिपरतन्त्रं प्रवर्तते एव। अनुमानादिष्वपि मनसः अपेक्षा वर्तते इत्युक्ते मनसः कारणत्वमस्ति। कदा? लिङ्गादिकं वर्तते, लिङ्गज्ञानादिकम् अस्ति चेत् तर्हि लिङ्गादिपरतन्त्रम् अनुमानादिस्थले अनुमित्यार्थम् अपि मनसः करणत्वं न कारणत्वम् अस्ति। अनुमानादिष्वपि लिङ्गादिसहायम् इत्युक्ते परतन्त्रतया इत्येव आशयः। सहायम् इति स्थितिः। अत्र चक्षुश्रोत्रयोः प्राप्यकारित्वे इदानीम् अर्थगण्डा जाता खलु। अत्र इदं समापयामः।